हरे कृष्णा, श्री श्री शिक्षाष्टकम की जय श्री चैतन्य महाप्रभु की जय चेतो दर्पणमार्जनं भवमहादावाग्निनिर्वापणं श्रेयः कैरवचन्द्रिकावितरणं विद्यावधूजीवनम् आनन्दाम्बुदिवर्दनं प्रतिपदं पूर्णामृतास्वादनं सर्वात्मस्नपनं परं विजयते श्रीकृष्णसङ्कीर्तनम् नाम्नामकारि बहुधा निज सर्वशक्तिस्तत्रार्पिता नियमितः स्मरणेन कालः एतादृशी तव कृपा भगवन्ममापि दुर्दैवमीदृशामिहा जनिनानुरागः तृणादपि सुनीचेना तरोरिवासहिष्णुना अमानि देना कीर्तनीयः सदा हरिः न धनं न जनं न सुन्दरीं कवितां वा जगदीशकामये मम जन्मनि जन्मनीश्वरे भवताद्भक्तिरहयितुकी त्वयि ऐनन्दतनुजकिङ्करं पतितं मां विषमे भवाम्बुधौ कृपया तव पादपङ्कजास्ति तदूलीसदृशं विचिन्तया नयनं गलदश्रुधारया वदनं गद्गदहृदया गिरा पुलकैर्निचितं वपुः कदा तव नामग्रहणे भविष्यति युगायितं निमेषेणा चक्षुषा प्रावृषायितं शून्यायितं जगत्सर्वं गोविन्दविरहेण मे आश्लिषवापादरतां पिनष्टु माम् अदर्शनान् मर्महतां करोतु वा यथा तथा वा विदधातु लम्पटो मत्प्राणनाधस्तु स एव नापरः हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा हरे रामा राम रामा हरे हरे श्री श्री शिक्षाष्टकम की जय श्री चैतन्य महाप्रभु की जय हरे कृष्ण